महालक्ष्मी के 108 नाम का जाप करने से धन धान्य, सुख, समृद्धि, वैभव, कीर्ति, ऐश्वर्य और आरोग्य प्राप्त होता है। साथ ही जीवन के सभी कष्ट और दुख दूर होते हैं। यह माँ लक्ष्मी को प्रसन्न करने का एक प्रभावी तरीका माना जाता है, जिससे कि उनकी कृपा बनी रहती है और जीवन में खुशहाली और सम्मान प्राप्त होता है। ॐ प्रकृते नमः। ॐ विकृते नमः। ॐ विद्यायै नमः। ॐ सर्वभूतहितप्रदायै नमः। ॐ श्रद्धायै नमः। ॐ विभूत्यै नमः। ॐ सुरभ्यै नमः। ॐ परमात्मिकायै नमः। ॐ वाचे नमः। ॐ पद्मालयायै नमः। ॐ पद्मायै नमः। ॐ सूचये नमः। ॐ स्वाहायै नमः। ॐ स्वधायै नमः। ॐ सुधायै नमः। ॐ धन्यायै नमः। ॐ हिरण्यम्यै नमः। ॐ लक्ष्म्यै नमः। ॐ नित्यपुष्टायै नमः। ॐ विभावर्यै नमः। ॐ आदित्यै नमः। ॐ दित्यै नमः। ॐ दीपायै नमः। ॐ वसुधायै नमः। ॐ वसुधारिण्यै नमः। ॐ कमलायै नमः। ॐ कान्तायै नमः। ॐ कामाक्ष्यै नमः। ॐ शिरोदसम्भवायै नमः। ॐ अनुग्रहप्रदायै नमः। ॐ बुद्धै नमः। ॐ अनघायै नमः। ॐ हरिवल्लभायै नमः। ॐ अशोकायै नमः। ॐ अमृतायै नमः। ॐ दीप्तायै नमः। ॐ लोकशोकविनाशिन्यै नमः। ॐ धर्मनीलयायै नमः। ॐ करुणायै नमः। ॐ लोकमात्रै नमः। ॐ पद्मप्रियायै नमः। ॐ पद्महस्तायै नमः। ॐ पद्माक्षै नमः। ॐ पद्मसुन्दर्यै नमः। ॐ पद्मोद्भवायै नमः। ॐ पद्ममुख्यै नमः। ॐ पद्मनाभप्रियायै नमः। ॐ रमायै नमः। ॐ पद्ममालाधरायै नमः। ॐ देव्यै नमः। ॐ पद्मिन्यै नमः। ॐ पद्मगन्धिन्यै नमः। ॐ पुण्यगन्धायै नमः। ॐ सुप्रसन्नायै नमः। ॐ प्रसादाभिमुख्यै नमः। ॐ प्रभायै नमः। ॐ चन्द्रवदनायै नमः। ॐ चन्द्रायै नमः। ॐ चन्द्रसहोदर्यै नमः। ॐ चतुर्भुजायै नमः। ॐ चन्द्ररूपायै नमः। ॐ इन्दिरायै नमः। ॐ इन्दुशीतलायै नमः। ॐ आह्लादजनन्यै नमः। ॐ पुष्ट्यै नमः। ॐ शिवायै नमः। ॐ शिवकर्यै नमः। ॐ सत्यायै नमः। ॐ विमलायै नमः। ॐ विश्वजन्यै नमः। ॐ तुष्टयै नमः। ॐ दारिद्र्यनाशिन्यै नमः। ॐ प्रीतिपुष्करिण्यै नमः। ॐ शान्तायै नमः। ॐ शुल्कमाल्याम्बरायै नमः। ॐ श्रियै नमः। ॐ भास्कर्यै नमः। ॐ बिल्वनीलयायै नमः। ॐ वरारोहायै नमः। ॐ यशस्विन्यै नमः। ॐ वसुन्धरायै नमः। ॐ उदाराङ्गै नमः। ॐ हरिण्यै नमः। ॐ हेममालिन्यै नमः। ॐ धनधान्यकर्यै नमः। ॐ सिद्धयै नमः। ॐ स्त्रैण्यतौम्यायै नमः। ॐ शुभप्रदायै नमः। ॐ नृपवेशमगतानन्दायै नमः। ॐ वरलक्ष्म्यै नमः। ॐ वसुप्रदायै नमः। ॐ शुभायै नमः। ॐ हिरण्यप्राकारायै नमः। ॐ समुद्रतनयायै नमः। ॐ जयायै नमः। ॐ मङ्गलादेव्यै नमः। ॐ विष्णुवक्षस्थलस्थितायै नमः। ॐ विष्णुपत्न्यै नमः। ॐ प्रसन्नाक्षै नमः। ॐ नारायणसमाश्रितायै नमः। ॐ दारिद्र्यध्वंसिन्यै नमः। ॐ देव्यै नमः। ॐ सर्वोपद्रववारिण्यै नमः। ॐ नवदुर्गायै नमः। ॐ महाकाल्यै नमः। ॐ ब्रह्मा विष्णु शिवात्मिकायै नमः। ॐ त्रिकालज्ञानसम्पन्नायै नमः। ॐ भुवनेश्वर्यै नमः।